तया नस्तनुवाशन्तमया गिरिशन्तापि चाकशीः यामिशुम् गिरिशन्त हस्तेऽपि भर्ष्यस्तवे शिवाम् गिरित्रताम् कुरु माहि पुंसेः पुरुषम् जगत् शिवेन वचसात्त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिजगत यक्ष्मपुंसुमना असत् अध्यभोचरधिवक्ता प्रथमो दैव्योभिषक् अहीकश्च सर्वान् जम्भयम् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सु ये चे मा गुम् रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाहेणैमहे असौ योपसर्पतिनीनग्री वो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः ैनम् विश्वाभूतानि स दृष्टो मृडया नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधोये ये अस्य सत्त्वानोऽहम् तेभ्योऽकरम् नमः प्रमुञ्च धन्वरस्वमुभयोरात्रियोर्जाम् याश्च ते हस्त इषवः पराता भगवो वपा अवतत्यधनुत्वं सहस्राक्षसतेषुधे निषेद्य शल्यानाम् मुखा शिवो नः भव विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम्बुता अनेशन्नस्येषव आभुरस्य निषङ्गधिः या ते शेतिर्मीढृष्टमहस्ते बभूव ते धनुः तया स्वान्विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्याम् तव धन्वने परिदे धन्वनो हेतिरस्मान्वृणक्तु विश्वतः अपो यैषुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु विश्वेश्वराय महादेवाय त्रयम्भकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः मोहिरञ्जबाहवेशे नान्ये दिशां च पतयेन मो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमस्तस्पिञ्जराय ऋषीमते पथीनां पतयेन मो नमो बभ्रुशाय विं व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो, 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 नमो रुद्रा तथा यातविने क्षेत्राणां पतयेन मोनम सूताया हन्ताय वनानां नमो मोनमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताजौषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नम कृत्स्रवीताय यथा ते सत्त्वनां पतये नमः नमः सहमानाय नि व्याधिन आ व्याधिनीनां नमः ककुभाय निशङ्गिणे स्तेनानां पत येन नमो नि शङ्गिणैष जिमते पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पद येन नमो निचेरवे परिचरायारण्यानां पत येन मो नमः काविभ्यो जागुंसद्भ्योमुष्णतां पद येन मो नमोऽ ो नचरभ्यः प्रकुण्डानां पत येन मो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो मो नम इषुमद्यो धन्वादिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसूर्यभ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नम आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्र भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽस्वपतिभ्यश्च वो नमः नम आ व्याधिनेभ्यो विविध्यं देभ्यश्च भो नमो नमूगणाभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्स्पतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महाद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथे ज्यश्च नमो नमो रथे भ्यो रथपतिज्यश्च वो नमो नमस्सेना अभ्यस्ते नान्यज्यश्च वो नमो नमः क्षत्रुभ्यस् संग्रहेत्रभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलाले व्यक्करमरे वो नमो नमः पुञ्जिष्ठेभ्यो निशादेभ्यश्च वो नमो नमः ईशवृद्ध्य धनवृद्ध्यश्च वो नमो नमो मृगय

नमो भवाय च रुद्राय चनमशर्वाय च पशुपतये च नमो नीलग्रीवाय च च जनमकपर्दिने चव्युक्तकेशाय च च नमः सहस्राक्षाय च च नमो गिरिशाय च शिपिभीष्टाय जनमो विधुष्टमाय चेष्मते जनमो